सिद्धिविनायकाय नमः। अथ श्री विनायक स्तोत्र। देवदेवसुतं देवं जगद्विघ्नविनायकं हस्तिरूपं महाकायं सूर्यकोटिसमप्रभं वामनं जटिलं कान्तं हृस्वग्रीवं महोदरं धूम्रसिन्दूरयुद्गण्डं विकटं प्रकटोत्कटम् एकदन्तं प्रलम्बोष्ठं नागयज्ञोपवीतिनं त्र्यक्षं गजमुखं कृष्णं सुकृतं रक्तवाससं दन्तपाणिं च वरदं ब्रह्मण्यं ब्रह्मचारिणां पुण्यं गणपतिं दिव्यं विघ्नराजं नमाम्यहम्। देवं गणपतिं नाथं विश्वस्याग्रे तु गामिनां देवानामधिकं श्रेष्ठं नायकं सुविनायकं नमामि भगवं देवम् अद्भुतं गणनायकं वक्रतुण्डप्रचण्डाय उग्रतुण्डाय ते नमः। चण्डाय गुरुचण्डाय चण्डचण्डाय ते नमः। मत्तोन्मत्तप्रमत्ताय नित्यमत्ताय ते नमः। उमासुतं नमस्यामि गङ्गापुत्राय ते नमः। ओंकाराय वषट्कार स्वाहाकाराय ते नमः। मंत्रमूर्ते महायोगिन् जातवेदे नमो नमः। परशुपाशकहस्ताय गजहस्ताय ते नमः। मेघाय मेघवर्णाय मेघेश्वर नमो नमः। घोराय घोररूपाय घोरघोराय ते नमः। पुराणपूर्वपूज्याय पुरुषाय नमो नमः। मदोत्कटनमस्तेस्तु नमस्ते चण्डविक्रम। विनायक नमस्तेस्तु नमस्ते भक्तवत्सल। भक्तप्रियाय शान्ताय महातेजस्विने नमः। यज्ञाय यज्ञहोत्रे च यज्ञेशाय नमो नमः। नमस्ते शुक्लभस्मांग शुक्लमालाधराय च मदक्लिन्नकपोलाय गणाधिपतये नमः। रक्तपुष्पप्रियाय च रक्तचन्दनभूषित अग्निहोत्राय शान्ताय अपराजयते नमः। आखुवाहन देवेश एकदन्ताय ते नमः। शूर्पकर्णाय शूराय दीर्घदन्ताय ते नमः। विघ्नं हरतु देवेश शिवपुत्रो विनायकः। जपादस्येव होमाच्च सन्ध्योपासनसस्तथा विप्रो भवति वेदाढ्यः क्षत्रियो विजयी भवेत्। वैश्यो धनसमृद्धः स्यात् शूद्रः पापैः प्रमुच्यते। गर्भिणी जनयेत् पुत्रं कन्या भर्तारमाप्नुयात्। प्रवासी लभते स्थानं बद्धो बन्धात् प्रमुच्यते। इष्टसिद्धिमवाप्नोति पुनात्यासत्तमं कुलं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं सर्वकामप्रदं पुंसां पठतां शृणुतामपि। अथ श्री महालक्ष्मी कवच। अस्य श्री महालक्ष्मी कवच मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः
महालक्ष्मीर्देवता महालक्ष्मीप्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीस्पते। श्रीगुरुर्वाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहु द्वौ द्रविणी पातु करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही सखिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता नखान्तेजस्विनी पातु सर्वाङ्गं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये कवचेनावृताङ्गनां जनानां जयदा सदा मातेव सर्वसुखदा भव त्वममरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। अथ श्रीसूक्त ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपुहये श्रीर्मा देवीरजुषतां कांसोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीं
ईश्वरीं सर्वभूतानां तामिहोपभये श्रियां मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितवसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् अथ श्री अष्टलक्ष्मी स्तोत्रम् सुमनसवन्दित सुन्दरि माधवी चन्द्रसहोदरि हेममये मुनिगणमण्डित मोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मी सदा पालय माम् अहि कलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मी सदा पालय माम् जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मी सदा पालय माम् जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये रथगजतुरगपदादिसमावृत परिजनमण्डितलोकनुते हरिहर ब्रह्म सुपूजित सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मी रूपेण पालय माम् अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तविभूषित गाननुते सकलसुरासुरदेवमुनीश्वर मानववन्दित पादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मी त्वं पालय माम् जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चित कुङ्कुमधूसर
भूषितवासितवाद्यनुते कनकधरास्तुतिवैभववन्दित शङ्करदेशिकमान्यपदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम् प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषण शान्तिसमावृतहास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मि सदा पालय माम् धिमि धिमि धिन् धिमि धिन् धिमि धिन् धिमि दुन्दुभिनाद सुपूर्णमये घुम घुम घुं घुम घुं घुम घुं घुम शङ्खनिनाद सुवाद्यनुते वेदपुराणेतिहास सुपूजित वैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मीरूपेण पालय माम् श्रीमहालक्ष्म्यार्पणमस्तु देवदेवसुतं देवं जगद्विघ्नविनायकं हस्तिरूपं महाकायं सूर्यकोटिसमप्रभां वामनं जटिलं कान्तं ह्रस्वग्रीवं महोदरं धूम्रसिन्दूरयुद्गण्डं विकटं प्रकटोत्कटम् एकदन्तं प्रलम्बोष्ठं नागयज्ञोपवीतिनं त्र्यक्षं गजमुखं कृष्णं सुकृतं रक्तवाससं दन्तपाणिं च वरदं ब्रह्मण्यं ब्रह्मचारिणां पुण्यं गणपतिं दिव्यं विघ्नराजं नमाम्यहम् देवं गणपतिं नाथं विश्वस्याग्रेतुगामिनां देवानामधिकं श्रेष्ठं नायकं सुविनायकं नमामि भगवं देवम् अद्भुतं गणनायकं वक्रतुण्डप्रचण्डाय उग्रतुण्डाय ते नमः चण्डाय गुरुचण्डाय चण्डचण्डाय ते नमः मत्तोन्मत्तप्रमत्ताय नित्यमत्ताय ते नमः उमासुतं नमस्यामि गङ्गापुत्राय ते नमः ओंकाराय वषट्कार स्वाहाकाराय ते नमः मंत्रमूर्ते महायोगिन् जातवेदे नमो नमः परशुपाशकहस्ताय गजहस्ताय ते नमः मेघाय मेघवर्णाय मेघेश्वर नमो नमः घोराय घोररूपाय घोरघोराय ते नमः पुराणपूर्वपूज्याय पुरुषाय नमो नमः मदोत्कटनमस्तेस्तु नमस्ते चण्डविक्रम विनायक नमस्तेस्तु नमस्ते भक्तवत्सल भक्तप्रियाय शान्ताय महातेजस्विने नमः यज्ञाय यज्ञहोत्रे च यज्ञेशाय नमो नमः नमस्ते शुक्लभस्मांग शुक्लमालाधराय च मदक्लिन्नकपोलाय गणाधिपतये नमः रक्तपुष्पप्रियाय च रक्तचन्दनभूषित अग्निहोत्राय शान्ताय अपराजयते नमः
आखुवाहन देवेश एकदन्ताय ते नमः। शूर्पकर्णाय शूराय दीर्घदन्ताय ते नमः। विघ्नं हरतु देवेश शिवपुत्रो विनायकः। जपादस्येव होमाच्च सन्ध्योपासनसस्तथा विप्रो भवति वेदाढ्यः क्षत्रियो विजयी भवेत्। वैश्यो धनसमृद्धः स्यात् शूद्रः पापैः प्रमुच्यते। गर्भिणी जनयेत् पुत्रं कन्या भर्तारमाप्नुयात्। प्रवासी लभते स्थानं बद्धो बन्धात् प्रमुच्यते। इष्टसिद्धिमवाप्नोति पुनात्यासत्तमं कुलं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं सर्वकामप्रदं पुंसां पठतां शृणुतामपि। अथ श्री महालक्ष्मी कवच। अस्य श्री महालक्ष्मी कवच मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इंद्र उवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम्। आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीस्पते। श्रीगुरुर्वाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः। चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा। चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा। घ्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी। मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी। स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी। बाहुद्वौ द्रविणी पातु करौ हरिवराङ्गना। वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी। कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका। कटिं च पातु वाराही सखिनी देवदेवता। ऊरू नारायणी पातु जानुनी चन्द्रसोदरी। इंदिरा पातु जङ्घे मे पादौ भक्तनमस्कृता। नखान्तेजस्विनी पातु सर्वाङ्गं करुणामयी। ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः। ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये। कवचेनावृताङ्गनां जनानां जयदा सदा। मातेव सर्वसुखदा भव त्वममरेश्वरी। भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं। लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन्। नामत्रयमिदं जप्त्वा स याति परमां श्रियं। यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। अथ श्री सूक्त। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह। ताम आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं। श्रियं देवीमुपुभये
श्रीर्मा देवी रजुषतां कांसोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपभये श्रियां मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् अथ श्री अष्टलक्ष्मी स्तोत्रम् सुमनसवन्दित सुन्दरि माधवी चन्द्रसहोदरि हेममये मुनिगणमण्डित मोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मी सदा पालय माम् अहिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मी सदा पालय माम् जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि
धैर्यलक्ष्मी सदा पालय मां जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमयि रथ गज तुरग पदादि समावृत परिजन मंडित लोकनुते हरिहर ब्रह्म सुपूजित सेवित ताप निवारिणि पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मी रूपेण पालय माम् अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तविभूषित गाननुते सकलसुरासुरदेवमुनीश्वर मानववन्दित पादयुते जय जय हे मधुसूदन कामिनि संतान लक्ष्मी त्वं पालय माम् जय कमलासनि सद्गतिदायिनि ज्ञान विकासिनि गानमये अनुदिनमर्चित कुङ्कुमधूसर भूषित वासित वाद्यनुते कनकधरास्तुति वैभव वन्दित शंकर देशिक मान्यपदे जय जय हे मधुसूदन कामिनि विजय लक्ष्मी सदा पालय माम् प्रणत सुरेश्वरि भारति भार्गवी शोक विनाशिनि रत्नमये मणिमय भूषित कर्ण विभूषण शांति समावृत हास्य मुखे नवनिधि दायिनि कलिमल हारिणि कामित फल प्रद हस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मी सदा पालय माम् धिमि धिमि धिन धिमि धिन धिमि धिन धिमि दुन्दुभिनाद सुपूर्णमये घुम घुम घुं घुम घुं घुम घुं घुम शंखनिनाद सुवाद्यनुते वेद पुराणेतिहास सुपूजित वैदिक मार्ग प्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मी रूपेण पालय माम् श्री महालक्ष्म्यार्पणमस्तु देवदेवसुतं देवं जगद्विघ्नविनायकं हस्तिरूपं महाकायं सूर्यकोटिसमप्रभां वामनं जटिलं कान्तं हृस्वग्रीवं महोदरं धूम्रसिन्दूरयुद्गण्डं विकटं प्रकटोत्कटम् एकदन्तं प्रलम्बोष्ठं नागयज्ञोपवीतिनं त्र्यक्षं गजमुखं कृष्णं सुकृतं रक्तवाससं दन्तपाणिं च वरदं ब्रह्मण्यं ब्रह्मचारिणां पुण्यं गणपतिं दिव्यं विघ्नराजं नमाम्यहम् देवं गणपतिं नाथं विश्वस्याग्रेतुगामिनां देवानामधिकं श्रेष्ठं नायकं सुविनायकं नमामि भगवं देवं अद्भुतं गणनायकं वक्रतुण्ड प्रचण्डाय उग्रतुण्डाय ते नमः चण्डाय गुरुचण्डाय चण्डचण्डाय ते नमः मत्तोन्मत्तप्रमत्ताय नित्यमत्ताय ते नमः उमासुतं नमस्यामि गङ्गापुत्राय ते नमः ओंकाराय वषट्कार स्वाहाकाराय ते नमः
मन्त्रमूर्ते महायोगिन् जातवेदे नमो नमः। परशुपाशकहस्ताय गजहस्ताय ते नमः। मेघाय मेघवर्णाय मेघेश्वर नमो नमः। घोराय घोररूपाय घोरघोराय ते नमः। पुराणपूर्वपूज्याय पुरुषाय नमो नमः। मदोत्कटनमस्तेस्तु नमस्ते चण्डविक्रम। विनायक नमस्तेस्तु नमस्ते भक्तवत्सल। भक्तप्रियाय शान्ताय महातेजस्विने नमः। यज्ञाय यज्ञहोत्रे च यज्ञेशाय नमो नमः। नमस्ते शुक्लभस्मांग शुक्लमालाधराय च मदक्लिन्नकपोलाय गणाधिपतये नमः। रक्तपुष्पप्रियाय च रक्तचन्दनभूषित अग्निहोत्राय शान्ताय अपराजयते नमः। आखुवाहन देवेश एकदन्ताय ते नमः। शूर्पकर्णाय शूराय दीर्घदन्ताय ते नमः। विघ्नं हरतु देवेश शिवपुत्रो विनायकः। जपादस्येव होमाच्च सन्ध्योपासनसस्तथा विप्रो भवति वेदाढ्यः क्षत्रियो विजयी भवेत्। वैश्यो धनसमृद्धः स्यात् शूद्रः पापैः प्रमुच्यते। गर्भिणी जनयेत् पुत्रं कन्या भर्तारमाप्नुयात्। प्रवासी लभते स्थानं बद्धो बन्धात् प्रमुच्यते। इष्टसिद्धिमवाप्नोति पुनात्यासत्तमं कुलं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं सर्वकामप्रदं पुंसां पठतां शृणुतामपि। अथ श्री महालक्ष्मी कवच। अस्य श्री महालक्ष्मी कवच मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः। महालक्ष्मीर्देवता महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम्। आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीस्पते। श्रीगुरुर्वाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः। चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा। चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा। घ्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी। मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी। स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी। बाहुद्वौ द्रविणी पातु करौ हरिवराङ्गना। वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी। कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका। कटिं च पातु वाराही सखिनी देवदेवता। ऊरू नारायणी पातु जानुनी चन्द्रसोदरी। इंदिरा पातु जंघे मे पादौ भक्तनमस्कृता। नखान्तेजस्विनी पातु सर्वांगं करुणामयी। ब्रह्मणा लोकरक्षार्थं
निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये कवचेनावृताङ्गनां जनानां जयदा सदा मातेव सर्वसुखदा भव त्वमरीश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। अथ श्रीसूक्त ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपुभये श्रीर्मा देवी रजुषतां कांसोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपभये श्रियां मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। अथ श्री अष्टलक्ष्मी स्तोत्रम् सुमनस वन्दित सुन्दरि माधवी
चन्द्रसहोदरि हेममये मुनिगणमण्डितमोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम् अहिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम् जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम् जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये रथगजतुरगपदादिसमावृत परिजनमण्डितलोकनुते हरिहर ब्रह्म सुपूजित सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मी रूपेण पालय माम् अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तविभूषित गाननुते सकलसुरासुरदेवमुनीश्वर मानववन्दित पादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि त्वं पालय माम् जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चित कुङ्कुमधूसर भूषितवासित वाद्यनुते कनकधरास्तुति वैभववन्दित शङ्करदेशिकमान्यपदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम् प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषित कर्णविभूषण शान्तिसमावृत हास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मि सदा पालय माम् धिमि धिमि धिन् धिमि धिन् धिमि धिन् धिमि दुन्दुभिनाद सुपूर्णमये घुम घुम घुं घुम घुं घुम घुं घुम शङ्खनिनाद सुवाद्यनुते वेदपुराणेतिहास सुपूजित वैदिकमार्ग प्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मी रूपेण पालय माम् श्रीमहालक्ष्म्यार्पणमस्तु देवदेवसुतं देवं जगद्विघ्नविनायकं हस्तिरूपं महाकायं सूर्यकोटिसमप्रभं वामनं जटिलं कान्तं
हृस्वग्रीवं महोदरं धूम्रसिन्दूरयुद्गण्डं विकटं प्रकटोत्कटम् एकदन्तं प्रलम्बोष्ठं नागयज्ञोपवीतिनं त्र्यक्षं गजमुखं कृष्णं सुकृतं रक्तवाससं दन्तपाणिं च वरदं ब्रह्मण्यं ब्रह्मचारिणां पुण्यं गणपतिं दिव्यं विघ्नराजं नमाम्यहम् देवं गणपतिं नाथं विश्वस्याग्रे तु गामिनां देवानामधिकं श्रेष्ठं नायकं सुविनायकं नमामि भगवं देवम् अद्भुतं गणनायकं वक्रतुण्डप्रचण्डाय उग्रतुण्डाय ते नमः चण्डाय गुरुचण्डाय चण्डचण्डाय ते नमः मत्तोन्मत्तप्रमत्ताय नित्यमत्ताय ते नमः उमासुतं नमस्यामि गङ्गापुत्राय ते नमः ओंकाराय वषट्कार स्वाहाकाराय ते नमः मंत्रमूर्ते महायोगिन् जातवेदे नमो नमः परशुपाशकहस्ताय गजहस्ताय ते नमः मेघाय मेघवर्णाय मेघेश्वर नमो नमः घोराय घोररूपाय घोरघोराय ते नमः पुराणपूर्वपूज्याय पुरुषाय नमो नमः मदोत्कटनमस्तेस्तु नमस्ते चण्डविक्रम विनायक नमस्तेस्तु नमस्ते भक्तवत्सल भक्तप्रियाय शान्ताय महातेजस्विने नमः यज्ञाय यज्ञहोत्रे च यज्ञेशाय नमो नमः नमस्ते शुक्लभस्मांग शुक्लमालाधराय च मदक्लिन्नकपोलाय गणाधिपतये नमः रक्तपुष्पप्रियाय च रक्तचन्दनभूषित अग्निहोत्राय शान्ताय अपराजयते नमः आखुवाहन देवेश एकदन्ताय ते नमः शूर्पकर्णाय शूराय दीर्घदन्ताय ते नमः विघ्नं हरतु देवेश शिवपुत्रो विनायकः जपादस्येव होमाच्च सन्ध्योपासनसस्तथा विप्रो भवति वेदाढ्यः क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः पापैः प्रमुच्यते गर्भिणी जनयेत् पुत्रं कन्या भर्तारमाप्नुयात् प्रवासी लभते स्थानं बद्धो बन्धात् प्रमुच्यते इष्टसिद्धिमवाप्नोति पुनात्यासत्तमं कुलं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं सर्वकामप्रदं पुंसां पठतां शृणुतामपि अथ श्री महालक्ष्मी कवच अस्य श्री महालक्ष्मी कवच मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता महालक्ष्मी प्रीत्यर्थं जपे विनियोगः इंद्र उवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीस्पते श्रीगुरुर्वाच महालक्ष्म्यास्तु कवचं
प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी मुखं पातु महालक्ष्मीः कंठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहु द्वौ द्रविणी पातु करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही सखिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इंदिरा पातु जंघे मे पादौ भक्तनमस्कृता नखान्तेजस्विनी पातु सर्वांगं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये कवचेनावृताङ्गनां जनानां जयदा सदा मातेव सर्वसुखदा भवत्वमरीश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। अथ श्री सूक्त ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपुहये श्रीर्मा देवी रजुषतां कांसोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहये श्रियां मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता
मयि सम्भव करदम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितवसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् अथ श्री अष्टलक्ष्मी स्तोत्रम् सुमनस वन्दित सुन्दरि माधवी चन्द्रसहोदरि हेममये मुनिगणमण्डित मोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मी सदा पालय माम् अहिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मी सदा पालय माम् जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मी सदा पालय माम् जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये रथगजतुरगपदादिसमावृत परिजनमण्डितलोकनुते हरिहर ब्रह्म सुपूजित सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मी रूपेण पालय माम् अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तविभूषित गाननुते सकलसुरासुरदेवमुनीश्वर मानववन्दित पादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मी त्वं पालय माम् जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चित कुङ्कुमधूसर भूषितवासितवाद्यनुते कनकधरास्तुति वैभववन्दित शङ्करदेशिकमान्यपदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मी सदा पालय माम्
प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषण शान्तिसमावृतहास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मी सदा पालय माम् धिमि धिमि धिन् धिमि धिन् धिमि धिन् धिमि दुन्दुभिनाद सुपूर्णमये घुम घुम घुं घुम घुं घुम घुं घुम शङ्खनिनाद सुवाद्यनुते वेद पुराणेतिहास सुपूजित वैदिक मार्ग प्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मी रूपेण पालय माम् श्रीमहालक्ष्म्यार्पणमस्तु देवदेवसुतं देवं जगद्विघ्नविनायकम् हस्तिरूपं महाकायं सूर्यकोटिसमप्रभां वामनं जटिलं कान्तं हृस्वग्रीवं महोदरं धूम्रसिन्दूरयुद्गण्डं विकटं प्रकटोत्कटम् एकदन्तं प्रलम्बोष्ठं नागयज्ञोपवीतिनं त्र्यक्षं गजमुखं कृष्णं सुकृतं रक्तवाससं दन्तपाणिं च वरदं ब्रह्मण्यं ब्रह्मचारिणां पुण्यं गणपतिं दिव्यं विघ्नराजं नमाम्यहं देवं गणपतिं नाथं विश्वस्याग्रे तु गामिनां देवानामधिकं श्रेष्ठं नायकं सुविनायकं नमामि भगवं देवं अद्भुतं गणनायकं वक्रतुण्डप्रचण्डाय उग्रतुण्डाय ते नमः चण्डाय गुरुचण्डाय चण्डचण्डाय ते नमः मत्तोन्मत्तप्रमत्ताय नित्यमत्ताय ते नमः उमासुतं नमस्यामि गङ्गापुत्राय ते नमः ओंकाराय वषट्कार स्वाहाकाराय ते नमः मंत्रमूर्ते महायोगिन् जातवेदे नमो नमः परशुपाशकहस्ताय गजहस्ताय ते नमः मेघाय मेघवर्णाय मेघेश्वर नमो नमः घोराय घोररूपाय घोरघोराय ते नमः पुराणपूर्वपूज्याय पुरुषाय नमो नमः मदोत्कटनमस्तेस्तु नमस्ते चण्डविक्रम विनायक नमस्तेस्तु नमस्ते भक्तवत्सल भक्तप्रियाय शान्ताय महातेजस्विने नमः यज्ञाय यज्ञहोत्रे च यज्ञेशाय नमो नमः नमस्ते शुक्लभस्मांग शुक्लमालाधराय च मदक्लिन्नकपोलाय गणाधिपतये नमः रक्तपुष्पप्रियाय च रक्तचन्दनभूषित अग्निहोत्राय शान्ताय अपराजयते नमः आखुवाहन देवेश एकदन्ताय ते नमः शूर्पकर्णाय शूराय दीर्घदन्ताय ते नमः विघ्नं हरतु देवेश शिवपुत्रो विनायकः
जपादस्येव होमाच्च सन्ध्योपासनसस्तथा विप्रो भवति वेदाढ्यः क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः पापैः प्रमुच्यते गर्भिणी जनयेत् पुत्रं कन्या भर्तारमाप्नुयात् प्रवासी लभते स्थानं बद्धो बन्धात् प्रमुच्यते इष्टसिद्धिमवाप्नोति पुनात्यासत्तमं कुलं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं सर्वकामप्रदं पुंसां पठतां शृणुतामपि। अथ श्री महालक्ष्मी कवच। अस्य श्री महालक्ष्मी कवच मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इंद्र उवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीस्पते। श्रीगुरुर्वाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी मुखं पातु महालक्ष्मीः कंठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहुद्वौ द्रविणी पातु करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही सखिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इंदिरा पातु जंघे मे पादौ भक्त नमस्कृता नखान्तेजस्विनी पातु सर्वांगं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये कवचेनावृताङ्गनां जनानां जयदा सदा मातेव सर्वसुखदा भव त्वमरीश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा सौयाति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। अथ श्री सूक्त। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपुहये श्रीर्मा देवी रजुषतां कांसोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियां
चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपभये श्रियां मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् अथ श्री अष्टलक्ष्मी स्तोत्रम् सुमनसवन्दित सुन्दरि माधवि चन्द्रसहोदरि हेममये मुनिगणमण्डित मोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मी सदा पालय माम् अहिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मी सदा पालय माम् जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मी सदा पालय माम् जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये रथ गज तुरग पदादि समावृत
परिजनमण्डितलोकनुते हरिहर ब्रह्म सुपूजित सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मी रूपेण पालय माम् अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तविभूषित गाननुते सकलसुरासुरदेवमुनीश्वर मानववन्दित पादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि त्वं पालय माम् जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चित कुङ्कुमधूसर भूषितवासित वाद्यनुते कनकधरास्तुति वैभववन्दित शङ्कर देशिक मान्यपदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम् प्रणत सुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमय भूषित कर्णविभूषण शान्ति समावृत हास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मि सदा पालय माम् धिमि धिमि धिन् धिमि धिन् धिमि धिन् धिमि दुन्दुभिनाद सुपूर्णमये घुम घुम घुं घुम घुं घुम घुं घुम शङ्खनिनाद सुवाद्यनुते वेदपुराणेतिहास सुपूजित वैदिक मार्ग प्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मी रूपेण पालय माम् श्रीमहालक्ष्म्यार्पणमस्तु।